श्रीशनिस्तोत्रम्। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा पिण्डां हरतु मे शनिः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः, दीर्घचारः प्रसन्नात्मा
पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पिण्डां हर्तु मैसनी। श्री शनि स्तोत्रम् सम्पूर्णम्।